श्रीकृष्णजन्मस्तुतिः। केशवं केशिमथनं वासुकीर्नागशायिनं रासक्रीडाविलासाढ्यं कृष्णं वन्दे जगद्गुरुं। नारायणं नरहरिं नारदादिभिरर्चितं तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुं। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुं। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजं नवेन्दीवरसङ्काशं कृष्णं वन्दे जगद्गुरुं। विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनं तृष्णाभयप्रभेत्तारं कृष्णं वन्दे जगद्गुरुं। मधुसूदनं विधिनुतं बुधमानसवासितं दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुं। त्रिविक्रमं त्रिलोकेशं भवदादिविजयर्नुतं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं। वामनं श्रीमदाकारं कामितार्थफलप्रदं रामानुजं श्यामलोलं कृष्णं वन्दे जगद्गुरुं। श्रीधरं श्रीधरानुतं राधेयाद्यैर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुं। हृषीकेशं विषावासं भिषजं भवरोगिणां तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुं। पद्मनाभं पद्मनेत्रं पद्माहृतपद्मवम्भरम् अध्यात्ममुरलीलोतं कृष्णं वन्दे जगद्गुरुं। दामोदरं श्यामलाङ्गं सोमसूर्यविलोचनं चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुं। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिं कृष्णं वन्दे जगद्गुरुं। वासुदेवं व्यासनुतं भासुराभरणोज्ज्वलं दासपोषणसंसक्तं कृष्णं वन्दे जगद्गुरुं। प्रद्युम्नमाम्नानमयनं सद्योतनमयार्चितं वैद्यनाथं प्रपञ्चास्यं कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतं शुद्धसङ्कलमव्ययं शुद्धब्रह्मानन्दरूपं कृष्णं वन्दे जगद्गुरुं। नरोत्तमं पुराणेशं मुरदानववैरिणं करुणावर्णावासं कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापं भुवमानसवासिनम् आधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुं। नारसिंहं दारुणास्यं श्रीराम्बुधिनिकेतनं वीराग्रीसरमानन्दं कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलं सच्चिदानन्दवीर्याढ्यं कृष्णं वन्दे जगद्गुरुं। जनार्दनं घनाकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रमिन्द्रावरजं कपीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं। हरिं सुरासुरनुतं दुरालोकदुरीक्षणं परेशं मुरसंहारं कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुं। कृष्णस्तोत्रं चतुर्विंशे। एतत्सन्नागमगर्भितम् यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्णार्पणमस्तु। क्रीं कृष्णाय नमः। केशवं केशिमथनं वासुकीर्नागसायिनं रासक्रीडाविलासाढ्यं कृष्णं वन्दे जगद्गुरुं। नारायणं नरहरिं नारदादिभिरर्चितं तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुं। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुं। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजं नवेन्दिवरसङ्काशं कृष्णं वन्दे जगद्गुरुं। विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनं तृष्णाभयप्रभेत्तारं कृष्णं वन्दे जगद्गुरुं। मधुसूदनं विधिनुतं बुधमानसवासितं दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुं। त्रिविक्रमं त्रिलोकेशं भवदादिविजयनुतं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं। वामनं श्रीमदाकारं कामितार्थफलप्रदं रामानुजं श्यामलोलं कृष्णं वन्दे जगद्गुरुं। श्रीधरं श्रीधरानुतं राधेयाद्यैर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुं। हृषीकेशं विषावासं विशदं भवरोगिणां तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुं। पद्मनाभं पद्मनेत्रं पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोतं कृष्णं वन्दे जगद्गुरुं। दामोदरं श्यामलाङ्गं सोमसूर्यविलोचनं चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुं। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययं शङ्खचक्रगदापाणिं कृष्णं वन्दे जगद्गुरुं। वासुदेवं व्यासनुतं भासुराभरणोज्ज्वलं दासपोषणसंसक्तं कृष्णं वन्दे जगद्गुरुं। प्रद्युम्नमाम्नानमयनं सद्योतनमयार्चितं वैद्यनाथं प्रपञ्चास्यं कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतं शुद्धसङ्कलमव्ययं शुद्धब्रह्मानन्दरूपं कृष्णं वन्दे जगद्गुरुं। नरोत्तमं पुराणेशं मुरदानववैरिणं करुणावर्णावासं कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापं भुवमानसवासिनम् आधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुम्। नारसिंहं दारुणास्यं श्रीराम्बुधिनिकेतनं वीराग्रीसरमानन्दं कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलं सच्चिदानन्दवीर्याढ्यं कृष्णं वन्दे जगद्गुरुम्। जनार्दनं घनाकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रमिन्द्रावरजं कपीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतं। दुरालोकदुरीक्षणं परेशं मुरसंहारं कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुं। कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितं यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्णार्पणमस्तु। क्रीं कृष्णाय नमः। केशवं केशिमथनं वासुकीर्नागशायिनं रासक्रीडाविलासाढ्यं कृष्णं वन्दे जगद्गुरुं। नारायणं नरहरिं नारदादिभिरर्चितं तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुं। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुं। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजं नवेन्दिवरसङ्काशं कृष्णं वन्दे जगद्गुरुं। विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनं तृष्णाभयप्रभेत्तारं कृष्णं वन्दे जगद्गुरुं। मधुसूदनं विधिनुतं बुधमानसवासितं दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुं। त्रिविक्रमं त्रिलोकेशं भवदादिविजयनुतं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं। वामनं श्रीमदाकारं कामितार्थफलप्रदं रामानुजं श्यामलोलं कृष्णं वन्दे जगद्गुरुं। श्रीधरं श्रीधरानुतं राधेयाद्यैर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुं। हृषीकेशं विषावासं भिषजं भवरोगिणां तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुं। पद्मनाभं पद्मनेत्रं पद्माहृतपद्मवम्भरम् अध्यात्ममुरलीलोतं कृष्णं वन्दे जगद्गुरुं। दामोदरं श्यामलाङ्गं सोमसूर्यविलोचनं चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुं। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययं शङ्खचक्रगदापाणिं कृष्णं वन्दे जगद्गुरुं। वासुदेवं व्यासनुतं भासुराभरणोज्ज्वलं दासपोषणसंसक्तं कृष्णं वन्दे जगद्गुरुं। प्रद्युम्नमाम्नानमयनं सद्योतनमयार्चितं वैद्यनाथं प्रपञ्चास्यं कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतं शुद्धसङ्कलमव्ययं शुद्धब्रह्मानन्दरूपं कृष्णं वन्दे जगद्गुरुं। नरोत्तमं पुराणेशं मुरदानववैरिणं करुणावर्णावासं कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापं भुवमानसवासिनम् आधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुं। नारसिंहं दारुणास्यं श्रीराम्बुधिनिकेतनं वीराग्रेसरमानन्दं कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलं सच्चिदानन्दवीर्याढ्यं कृष्णं वन्दे जगद्गुरुम्। जनार्दनं घनाकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रमिन्द्रावरजं कपीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतं दुरालोकदुरीक्षणं परेशं मुरसंहारं कृष्णं वन्दे जगद्गुरुम्। श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुम्। कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितं यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्णार्पणमस्तु। क्रीं कृष्णाय नमः। केशवं केशिमथनं वासुकीर्नागशायिनं रासक्रीडाविलासाढ्यं कृष्णं वन्दे जगद्गुरुं। नारायणं नरहरिं नारदादिभिरर्चितं तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुं। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुं। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजं नवेन्दिवरसङ्काशं कृष्णं वन्दे जगद्गुरुं। विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनं तृष्णाभयप्रभेत्तारं कृष्णं वन्दे जगद्गुरुं। मधुसूदनं विधिनुतं बुधमानसवासितं दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुं। त्रिविक्रमं त्रिलोकेशं भवदादिविजयनुतं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं। वामनं श्रीमदाकारं कामितार्थफलप्रदं रामानुजं श्यामलोलं कृष्णं वन्दे जगद्गुरुं। श्रीधरं श्रीधरानुतं राधेयाद्यैर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुं। हृषीकेशं विषावासं विशदं भवरोगिणां तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुं। पद्मनाभं पद्मनेत्रं पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोतं कृष्णं वन्दे जगद्गुरुं। दामोदरं श्यामलाङ्गं सोमसूर्यविलोचनं चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुं। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययं शङ्खचक्रगदापाणिं कृष्णं वन्दे जगद्गुरुं। वासुदेवं व्यासनुतं भासुराभरणोज्ज्वलं दासपोषणसंसक्तं कृष्णं वन्दे जगद्गुरुं। प्रद्युम्नमाम्नानमयनं सद्योतनमयार्चितं वैद्यनाथं प्रपञ्चास्यं कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतं शुद्धसङ्कलमव्ययं शुद्धब्रह्मानन्दरूपं कृष्णं वन्दे जगद्गुरुं। नरोत्तमं पुराणेशं मुरदानववैरिणं करुणावर्णावासं कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापं भुवमानसवासिनम् आधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुम्। नारसिंहं दारुणास्यं श्रीरामबुधिनिकेतनम् वीराग्रीसरमानन्दं कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलं सच्चिदानन्दवीर्याढ्यं कृष्णं वन्दे जगद्गुरुम्। जनार्दनं घनाकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रमिन्द्रावरजं कपीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतं दुरालोकदुरीक्षणं परेशं मुरसंहारं कृष्णं वन्दे जगद्गुरुम्। श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुम्। कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितं यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्णार्पणमस्तु। क्रीं कृष्णाय नमः। केशवं केशिमथनं वासुकीर्नागशायिनं रासक्रीडाविलासाढ्यं कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिं नारदादिभिरर्चितं तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजं नवेन्दिवरसङ्काशं कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनं तृष्णाभयप्रभेत्तारं कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतं बुधमानसवासितं दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशं भवदादिविजयनुतं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारं कामितार्थफलप्रदं रामानुजं श्यामलोलं कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतं राधेयाद्यैर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुम्। हृषीकेशं विषावासं भिषजं भवरोगिणां तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुम्। पद्मनाभं पद्मनेत्रं पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोतं कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गं सोमसूर्यविलोचनं चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिं कृष्णं वन्दे जगद्गुरुम्। वासुदेवं व्यासनुतं भासुराभरणोज्ज्वलं दासपोषणसंसक्तं कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनं सद्योतनमयार्चितं वैद्यनाथं प्रपञ्चास्यं कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतं शुद्धसङ्कलमव्ययं शुद्धब्रह्मानन्दरूपं कृष्णं वन्दे जगद्गुरुम्। नरोत्तमं पुराणेशं मुरदानववैरिणं करुणावर्णावासं कृष्णं वन्दे जगद्गुरुम् अधोक्षजं सुधालापं भुवमानसवासिनम् आधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुम् नारसिंहं दारुणास्यं श्रीराम्बुधिनिकेतनं वीराग्रीसरमानन्दं कृष्णं वन्दे जगद्गुरुम् अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलं सच्चिदानन्दवीर्याढ्यं कृष्णं वन्दे जगद्गुरुम् जनार्दनं घनाकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम् उपेन्द्रमिन्द्रावरजं कपीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुम् हरिं सुरासुरनुतं दुरालोकदुरीक्षणं परेशं मुरसंहारं कृष्णं वन्दे जगद्गुरुम् श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुम् कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितं यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्णार्पणमस्तु। क्रीं कृष्णाय नमः। केशवं केशिमथनं वासुकीर्नागशायिनं रासक्रीडाविलासाढ्यं कृष्णं वन्दे जगद्गुरुं नारायणं नरहरिं नारदादिभिरर्चितं तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुं माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुं गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजं नवेन्दिवरसङ्काशं कृष्णं वन्दे जगद्गुरुं विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनं तृष्णाभयप्रभेत्तारं कृष्णं वन्दे जगद्गुरुं मधुसूदनं विधिनुतं बुधमानसवासितं दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुं त्रिविक्रमं त्रिलोकेशं भवदादिविजयनुतं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं वामनं श्रीमदाकारं कामितार्थफलप्रदं रामानुजं श्यामलोलं कृष्णं वन्दे जगद्गुरुं श्रीधरं श्रीधरानुतं राधेयाद्यैर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुं हृषीकेशं विषावासं भिषजं भवरोगिणां तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुं पद्मनाभं पद्मनेत्रं पद्माहृतपद्मवम्भरम् अध्यात्ममुरलीलुतं कृष्णं वन्दे जगद्गुरुं दामोदरं श्यामलाङ्गं सोमसूर्यविलोचनं चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुं सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययं शङ्खचक्रगदापाणिं कृष्णं वन्दे जगद्गुरुं वासुदेवं व्यासनुतं भासुराभरणोज्ज्वलं दासपोषणसंसक्तं कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनं सद्योतनमयार्चितं वैद्यनाथं प्रपञ्चास्यं कृष्णं वन्दे जगद्गुरुम् अनिरुद्धं ध्रुवनुतं शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपं कृष्णं वन्दे जगद्गुरुं नरोत्तमं पुराणेशं मुरदानववैरिणं करुणावर्णावासं कृष्णं वन्दे जगद्गुरुम् अधोक्षजं सुधालापं भुवमानसवासिनम् आधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुं नारसिंहं दारुणास्यं श्रीराम्बुधिनिकेतनं वीराग्रीसरमानन्दं कृष्णं वन्दे जगद्गुरुम् अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलं सच्चिदानन्दवीर्याढ्यं कृष्णं वन्दे जगद्गुरुं जनार्दनं घनाकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम् उपेन्द्रनिन्द्रावरजं कपीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं हरिं सुरासुरनुतं दुरालोकदुरीक्षणं परेशं मुरसंहारं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुं कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितं यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्णार्पणमस्तु। क्रीं कृष्णाय नमः। केशवं केशिमथनं वासुकीर्नागशायिनं रासक्रीडाविलासाढ्यं कृष्णं वन्दे जगद्गुरुं नारायणं नरहरिं नारदादिभिरर्चितं तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुं माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुं गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजं नवेन्दिवरसङ्कासं कृष्णं वन्दे जगद्गुरुं विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनं तृष्णाभयप्रभेत्तारं कृष्णं वन्दे जगद्गुरुं मधुसूदनं विधिनुतं बुधमानसवासितं दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुं त्रिविक्रमं त्रिलोकेशं भवदादिविजयर्नुतं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं वामनं श्रीमदाकारं कामितार्थफलप्रदं रामानुजं श्यामलोलं कृष्णं वन्दे जगद्गुरुं श्रीधरं श्रीधरानुतं राधेयाद्यैर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुं हृषीकेशं विषावासं विशदं भवरोगिणां तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुं पद्मनाभं पद्मनेत्रं पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोतं कृष्णं वन्दे जगद्गुरुं दामोदरं श्यामलाङ्गं सोमसूर्यविलोचनं चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुं। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिं कृष्णं वन्दे जगद्गुरुं वासुदेवं व्यासनुतं भासुराभरणोज्ज्वलं दासपोषणसंसक्तं कृष्णं वन्दे जगद्गुरुं प्रद्युम्नमाम्नानमयनं सद्योतनमयार्चितं वैद्यनाथं प्रपञ्चास्यं कृष्णं वन्दे जगद्गुरुम् अनिरुद्धं ध्रुवनुतं शुद्धसङ्कलमव्ययं शुद्धब्रह्मानन्दरूपं कृष्णं वन्दे जगद्गुरुं नरोत्तमं पुराणेशं मुरदानववैरिणं करुणावर्णावासं कृष्णं वन्दे जगद्गुरुम् अधोक्षजं सुधालापं भुवमानसवासिनम् आधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुं नारसिंहं दारुणास्यं श्रीराम्बुधिनिकेतनं वीराग्रीसरमानन्दं कृष्णं वन्दे जगद्गुरुम् अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलं सच्चिदानन्दवीर्याढ्यं कृष्णं वन्दे जगद्गुरुं जनार्दनं घनाकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम् उपेन्द्रमिन्द्रावरजं कपीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं हरिं सुरासुरनुतं दुरालोकदुरीक्षणं परेशं मुरसंहारं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुं कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितं यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्णार्पणमस्तु। क्रीं कृष्णाय नमः। केशवं केशिमथनं वासुकीर्नागसायिनं रासक्रीडाविलासाढ्यं कृष्णं वन्दे जगद्गुरुं नारायणं नरहरिं नारदादिभिरर्चितं तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुं माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुं गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजं नवेन्दिवरसङ्कासं कृष्णं वन्दे जगद्गुरुं विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनं तृष्णाभयप्रभेत्तारं कृष्णं वन्दे जगद्गुरुं मधुसूदनं विधिनुतं बुधमानसवासितं दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुं त्रिविक्रमं त्रिलोकेशं भवदादिविजयर्नुतं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं वामनं श्रीमदाकारं कामितार्थफलप्रदं रामानुजं सामलोलं कृष्णं वन्दे जगद्गुरुं श्रीधरं श्रीधरानुतं राधेयाद्यैर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुं हृषीकेशं विषावासं विशदं भवरोगिणां तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुं। पद्मनाभं पद्मनेत्रं पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलूतं कृष्णं वन्दे जगद्गुरुं दामोदरं श्यामलाङ्गं सोमसूर्यविलोचनं चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुं सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययं शङ्खचक्रगदापाणिं कृष्णं वन्दे जगद्गुरुं वासुदेवं व्यासनुतं भासुराभरणोज्ज्वलं दासपोषणसंसक्तं कृष्णं वन्दे जगद्गुरुं प्रद्युम्नमाम्नानमयनं सद्योतनमयार्चितं वैद्यनाथं प्रपञ्चास्यं कृष्णं वन्दे जगद्गुरुम् अनिरुद्धं ध्रुवनुतं शुद्धसङ्कलमव्ययं शुद्धब्रह्मानन्दरूपं कृष्णं वन्दे जगद्गुरुं नरोत्तमं पुराणेशं मुरदानववैरिणं करुणावर्णावासं कृष्णं वन्दे जगद्गुरुम् अधोक्षजं सुधालापं भुवमानसवासिनम् आधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुं नारसिंहं दारुणास्यं श्रीराम्बुधिनिकेतनं वीराग्रीसरमानन्दं कृष्णं वन्दे जगद्गुरुम् अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलं सच्चिदानन्दवीर्याढ्यं कृष्णं वन्दे जगद्गुरुं जनार्दनं घनाकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम् उपेन्द्रमिन्द्रावरजं कपीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं हरिं सुरासुरनुतं दुरालोकदुरीक्षणं परेशं मुरसंहारं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुं कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितं यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्णार्पणमस्तु। क्रीं कृष्णाय नमः। केशवं केशिमथनं वासुकीर्नागशायिनं रासक्रीडाविलासाढ्यं कृष्णं वन्दे जगद्गुरुं नारायणं नरहरिं नारदादिभिरर्चितं तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुं माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुं गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजं नवेन्दिवरसङ्कासं कृष्णं वन्दे जगद्गुरुं विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनं तृष्णाभयप्रभेत्तारं कृष्णं वन्दे जगद्गुरुं मधुसूदनं विधिनुतं बुधमानसवासितं दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुं त्रिविक्रमं त्रिलोकेशं भवदादिविजयर्नुतं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं वामनं श्रीमदाकारं कामितार्थफलप्रदं रामानुजं सामलोलं कृष्णं वन्दे जगद्गुरुं श्रीधरं श्रीधरानुतं। राधेयाद्यैर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुं हृषीकेशं विषावासं विशदं भवरोगिणां तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुं पद्मनाभं पद्मनेत्रं पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोतं कृष्णं वन्दे जगद्गुरुं दामोदरं श्यामलाङ्गं सोमसूर्यविलोचनं चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुं सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययं शङ्खचक्रगदापाणिं कृष्णं वन्दे जगद्गुरुं वासुदेवं व्यासनुतं भासुराभरणोज्ज्वलं दासपोषणसंसक्तं कृष्णं वन्दे जगद्गुरुं प्रद्युम्नमाम्नानमयनं सद्योतनमयार्चितं वैद्यनाथं प्रपञ्चास्यं कृष्णं वन्दे जगद्गुरुम् अनिरुद्धं ध्रुवनुतं शुद्धसङ्कलमव्ययं शुद्धब्रह्मानन्दरूपं कृष्णं वन्दे जगद्गुरुं नरोत्तमं पुराणेशं मुरदानववैरिणं करुणावर्णावासं कृष्णं वन्दे जगद्गुरुम् अधोक्षजं सुधालापं भुवमानसवासिनम् आधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुं नारसिंहं दारुणास्यं श्रीराम्बुधिनिकेतनं वीराग्रीसरमानन्दं कृष्णं वन्दे जगद्गुरुम् अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलं सच्चिदानन्दवीर्याढ्यं कृष्णं वन्दे जगद्गुरुं जनार्दनं घनाकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम् उपेन्द्रमिन्द्रावरजं कपीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुं हरिं सुरासुरनुतं दुरालोकदुरीक्षणं परेशं मुरसंहारं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुं कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितं यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्णार्पणमस्तु। क्रीं कृष्णाय नमः।